गिरा महोदय प्रार्थनां करोतु। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। हरि ओम् नमः सर्वेभ्यः पुनरेकवारं। तर्हि अग्रे सरेम। तर्हि तावत्पर्यन्तं यत् पठितं तेषां विषये प्रश्नाः सन्ति चेत् तेषां चर्चां कुर्मः। प्रश्नानां विषये सन्ति वा प्रश्नाः? अस्माकं पाठ एवं विस्मरति। अस्तु अस्तु, वयं कर्मणि प्रयोगस्य विषये पठितवन्तः। Yeah, आम् that's correct. आम् आम् हा, तत्र च मम स्मरणमस्ति। I had a question on page 134. हा, 20तमाध्यायस्य खलु तत्र? Yeah. हा, So, Bhrata Dronim Shalayati. भ्राता द्रोणिं पेज् 134 इति उक्तवान् भवान्। 135. 135 अस्तु। हा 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 हा। Droni is like Nadi, is it? द्रोणी, एकनिमिषम् अत्र लिखामि तर्हि सर्वेषां कृते अपि स्पष्टता भवति। Dronim is it's like a bucket, right? स्क्रीन् 1 Shalayati is cleaning. Clean. दृश्यते वा मम स्क्रीन्? Dishate. हा, एकनिमिषम्, एतस्य रचना अत्र भवतु। भ्राता, द्रोणीम् इति अस्ति खलु? Dronim Yes. Shalayati. क्षालयति, Shalayati. Yeah. क्षालयति, ककारशकारयोजनेन मेलनेन क्ष इति संयुक्तो वर्णः। Mhm. तर्हि अत्र द्रोणी इति कीदृशं पदम् इति? हा, द्रोणी इति नदीवत्, कूपी, Nadi. नदीवत्। आम्, Okay. ईकारान्त स्त्रीलिङ्गपदम्। Uh-huh. द्रोणी, द्रोण्यो, द्रोण्यः, द्रोणीं, द्रोण्यो, द्रोणीः, द्रोण्या, Droni. Correct. द्रोणीभ्याम्। Correct. आम्, नदीवत्। Nadi. उत्तमम्। Nadi. Yeah. अन्यः? I have a question regarding the Hmm, page number 138. hmm, It's a little confused because it says Bhakta, the second भक्तः sentence, it says पुष्पाणि चिनोति। Bhakta Pushpani Chinoti. Hmm, In that, Bhakta is Prathama Vibhakti, correct? पुष्पाणि चिनोति इति वाक्यम्। Mhm. दृश्यते वा Or सर्वैः? गौरव Dishate. महोदय, पुस्तकमस्ति Am खलु am गौरव महोदय समीपे? हा, am. एकनिमिष अत्र। हा, सर्वेषाम् अत्र भवति। हा, भक्ता पुष्पाणि चिनोति। अत्र भवती एव वदतु, क्रियापदं किम् अत्र? Chinoti. चिनोति। Chinoti. चिय धातुः, चिय चयने इत्युक्ते चूस्। चिनोति इस् Choose. पिकिङ्ग् अप्। हा, Picking up. धातु अपि स्मरति वा सर्वे? Select. Choose. I think normally also look up the dhatu, it will be useful. Chinoti, chiya chayane iti dhatuः। चिय इति य इति अनुबन्धः अस्ति तत्र,
यथा डुक्रयकरणे इति अस्माभिः पठितं खलु, चिनोति, चिय चयने, टु कलेक्ट, So, टु सेलेक्ट, टु पिक. हा, the dhatu is chi, right? Or the whole thing? Chi धा chayane. तत्र ची इति धातुः, Mm-hmm. व्यवहारे धातुः ची एव. तर्हि अत्र य इति धातुपाठे अस्ति. य इत्यनेन तस्य लट्लकार, क्षम्यतां, परस्मैपदी आत्मनेपदी इति उभयपदित्वं सूचयति य इति. महर्षि पाणिनि किं कृतवान्, केवलं तत्र तदा लिखितं नास्ति खलु, केवलं मौखिकी शिक्षणं, सर्वं मौखिकी परम्परा. तर्हि चिय चयने इति य इति दृष्ट्वा किं ज्ञायते अस्माभिः, अयं धातुः उभयपदी इति. Ubhayapari. डुक्रैकरणे करोति, कुरुते, तथा. साक्षात् धातुः ची एव. अस्य नाम अस्ति अनुबन्धः. अत्र लिखामि एकवारं, तस्य प्रयोगम् कुर्वन् अस्ति बहुवारं. तर्हि एकवारं तस्य अनुबन्धः इति तस्य नाम. अनुबन्धः इति उदाहरणार्थं चिय चयने इति धातुपाठे लिखितमस्ति. चिय चयने, अत्र चिय चयने इत्युक्ते किं धातुपाठे लिखितं, चिय इति धातुः, चयने इति अर्थः इति स्पष्टम्. धातुपाठे आम् आवली अस्ति, तत्र चिय चयने इति अस्ति. तर्हि चयने इति धातोः अर्थः. चिय इत्युक्ते किं, तर्हि अत्र ची इति साक्षात् धातुः, य इति अनुबन्धः. तर्हि अनुबन्धः अयम्. स्पष्टम्. उदाहरणार्थम् अन्यत्, डुक्रे करणे. अनुबन्धः इत्युक्ते हा, अनुबन्धः किञ्चित् अन्यान् विशेषान् सूचयति. यथा डुक्रे करणे इति धातुपाठे लिखितमस्ति. आम् अत्र डु इति अनुबन्धः, डु य, एते द्वे अपि अनुबन्धौ. साक्षात् धातुः कः, कृ इत्येव धातुः. तर्हि डु इत्यस्य किञ्चित् अर्थमस्ति. यथा फुट्नोट् अस्ति खलु, अस्माकं कुत्रापि किञ्चित् लिखितमस्ति तर्हि फुट्नोट् अस्ति. तर्हि एते फुट्नोट्स् तथा तस्मिन् काले लिखितं नासीत्. तर्हि डु इत्यस्य किञ्चित् अर्थः अस्ति, य इत्यस्य किञ्चित् अर्थः. यथा सर्वेषाम् अनुबन्धानां कः अर्थः इत्यस्य विषये एकः ग्रन्थः अस्ति, अनुबन्धानां कः अर्थः. तर्हि तस्य इदानीमेव चिन्ता मास्तु. तर्हि डु य इति अनुबन्धौ, कृ इति धातुः. तर्हि साक्षात् कृ, करोति, कुरुते इति रूपाणि. अत्र ची इति धातुः. स्पष्टम्. एतत् सर्वम् अहं वदन् अस्मि यतोहि भवन्तः सर्वे अष्टाध्याय्यामपि पश्यन्ति खलु अर्थः किमिति. तर्हि तत्र गत्वा अत्र तु ची दत्तमस्ति, अत्र ची अस्ति, य इत्यस्य कः अर्थः इति अस्माभिः ज्ञातव्यम्. स्पष्टम्. स्पष्टम् तर्हि अत्र चिनोति इति क्रियापदं. कः चिनोति, अत्र कर्तृपदं किम्, Bhakta. भक्ता. भक्ता इत्युक्ते किम्, Bhakta means devotee. सत्यं. बहुवचन. बहुवचनमस्ति वा, Nasti. नो. रामः रामो रामाः इति भवितुमर्हति. रामः रामो रामाः भवति चेत् तत्र विसर्गः भवतु. भक्तः भक्तौ भक्ताः, तावत् खलु भवतः चिन्तनं. तथा अत्र नास्ति. अत्र केवलं भक्ता इत्येव दत्तमस्ति. तर्हि भक्ता इति आकारान्त स्त्रीलिङ्गपदम् इति चिन्तयन्तु. आकारान्त स्त्रीलिङ्गपदं. तस्य विषये एव पुनरेकवारमपि चिन्तयन्तु. यदि अत्र भक्ताः भवेत् तर्हि अत्र चिनोति इत्यस्य स्थाने चिन्वन्ति, चिन्वन्ति, चिन्वन्ति चिन्वन्ति इति भवति, न तु चिनोन्ति इति. चिन्वन्ति तस्य बहुवचनरूपं चिन्वन्ति. तर्हि भक्ताः पुष्पाणि चिन्वन्ति. अत्र द्वैवचने कः भवति, चिनुतः, चिनुतः.
चिनुतः चिनोति चिनुतः चिन्वन्ति इति रूपाणि अयं धातुः भ्वादिगणस्य नास्ति अयं धातुः नो प्रत्ययः स्वादिगणस्य आम् पञ्चमः गणः गणस्य विषये अपि पूर्वम् एकवारम् उक्तवान् खलु स्वादिगणस्य धातूनाम् एतादृशं रूपाणि चिनोति चिनुतः चिन्वन्ति स्पष्टं वा Spasham. Spashtam. I was just little confused with bhakta is सत्यं उत्तमः प्रश्नः तर्हि अत्र किं कर्तव्यम् अस्माभिः कर्मणि कथं भवति अस्य bhaktaya तर्हि आरम्भे अत्र कर्मपदं किमस्ति कर्तरि वाक्य कर्तरि प्रयोगः अस्ति खलु अस्मिन् वाक्ये pushpe pushpani पुष्पाणि पुष्पाणि इति नपुंसकलिङ्गपदं तस्य प्रथमा द्वितीया विभक्तिरूपाणि समानानि saman. फलं फले फलानि फलं फले फलानि पुष्पं पुष्पे पुष्पाणि प्रथमा विभक्तौ द्वितीया विभक्तौ पुष्पाणि पुष्पं पुष्पं पुष्पे पुष्पाणि पुष्पाणि तर्हि पुष्पाणि एव अत्र कर्मपदं कर्मणि प्रयोगे तस्य प्रथमा विभक्तिरूपम् अत्र द्वितीया विभक्तिरूपम् अत्र प्रथमा विभक्तिरूपम् यद्यपि रूपं समानं तर्हि पुष्पाणि पुष्पाणि तर्हि अत्र क्रियापदस्य परिवर्तनं कथं भवति चीयते Chiyate. चीयते चीयन्ते कथं चीयन्ति it is like should or buy, it is buy, right? बाय कर्मणि खलु चीयन्ते केन चीयन्ते कया चीयन्ते Bhaktaya. भक्तया लता लतया लता इत्यस्य किं लतया भक्ता इत्यस्य तृतीया विभक्तिरूपं भक्तया भक्तया पुष्पाणि चीयन्ते तर्हि अत्र कः अर्थः कर्मणि प्रयोगः तत्र बहूनि पुष्पाणि सन्ति पुष्पाणि चीयन्ते कया चीयन्ते भक्तया चीयन्ते अर्थभेदः अस्ति वा अत्र नो कर्तरि प्रयोगे कर्मणि प्रयोगे अर्थभेदः अस्ति वा साक्षात् Nasti. नास्ति तादृशम् अर्थभेदः नास्ति किन्तु किञ्चित् भेदः तु अस्ति एव कः भेदः इत्युक्ते अत्र कर्तृत्वस्य प्राधान्यम् अत्र किं भवति कर्तृत्वस्य प्राधान्यम् अत्र कर्मणः प्राधान्यम् कर्मणः तर्हि अस्माकं भारतीयसंस्कृत्यां संस्कृतौ संस्कृत्यां खलु संस्कृतिः इति स्त्रीलिङ्गपदं कर्तृत्वस्य प्राधान्यं नास्ति प्रायः यदि अस्माकं ये प्रसिद्धाः ग्रन्थाः सन्ति तत्र बहुवारं कर्मणि प्रयोगस्यैव बाहुल्यं दृश्यते we use a lot of karmani prayog the emphasis on doer is less this is a cultural thing what happened is more important who did it is okay good to know nice to know okay But so when we are reading a lot of kathas, right, I think or I don't know in Chandamama, all those Kartari. we see but we see karmani is depending on the author generally they gravitate towards the Karmani. yeah Correct. If it's a regular writer who has studied Sanskritam and Shastrani, then Karmani will be profusely used. But if you look at Samskrita Bharati books nowadays, they would use more Kartari. Why? Because in most of our other languages we use Kartari Prayoga. And because Karmani Prayoga is there, people will get confused. The adoption of language will be slowed down. They say, okay, let's talk about Kartari Prayoga. Spashtam? अस्तु तर्हि एतत् स्पष्टं वा चिनोति इत्यस्य चीयन्ते इति भवति चीयन्ते अस्ति वा चीयते किं तत्र दत्तमस्ति वा चीयते so chiyante will be bahuvachan, right? सत्यं सत्यं किन्तु ची दीर्घ एव अस्ति खलु Okay. This is correct, right? Whatever I wrote here. Chiyante. चीयन्ते आम् chi dhatu ची धातुः चीयते अत्र पेज् 137 मध्ये दत्तमस्ति खलु गो टु पेज् 137 तत्र अधोभागे विशेषक्रियापदानि इति कोष्टकः अस्ति
आम् तत्र किमस्ति धातुः जी ची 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 एतादृशाः धातवः दत्ताः। जी इत्युक्ते किं? जयति, वयं जानीमः, जयति। कर्मणि किं भवति? जीयते। यद्यपि साक्षात् धातो ह्रस्वः अस्ति, धातोः ह्रस्वत्वं दृश्यते वा? जी आम् जी वा ची वा? तर्हि कर्मणि जीयते। ची चिनोति, किन्तु कर्मणि किं भवति? ची चीयते। दीर्घ अस्ति, चीयते। तथैव अन्यत्र एते एव द्वौ धातु अत्र दत्तौ, तस्य विषये एव चिन्तयन्तु। विशेषधातवः, विशेषक्रियापदानि इति अत्र दत्तमस्ति। तथैव अधि इ इति धातुः, इ इति धातुः प्रायः इङ् गतौ इति अस्ति। तर्हि पठनस्य विषये एव अधीते इत्युक्ते अध्ययनम् इति वयं जानीमः। अध्यापकः, अध्ययनं, कः अर्थः? पठनं। पठनं। तत्र यदि भवन्तः चिन्तयन्ति तर्हि अत्र पश्यन्तु, इ धातुः अध्ययने, इङ् अध्ययने, टु स्टडी टु लर्न्, केवलम् इ एव धातुः। दृश्यते वा मम स्क्रीन्? आं दृश्यते। केवलं धातुः इ एव। अनुबन्धसहितधातुः इङ् अध्ययने, यथा अहम् उक्तवान्, अत्र गुकारः अस्ति, सः अनुबन्धः, साक्षात् धातुः इ एव। कः अर्थः अस्य धातोः? टु स्टडी टु लर्न्, अध्ययने। तत्र किं भवति? अस्य धातोः सर्वदा उपसर्गसहित एव प्रयोगः भवति। अस्य धातोः प्रयोगः सर्वदा उपसर्गसहित एव भवति। अत्र दत्तं खलु, क्षम्यताम्। अयं धातुः नित्यम् अधिपूर्वकः एव प्रयुज्यते। इत्युक्ते अयं धातुः प्रयुज्यते इत्युक्ते किं? कर्मणि प्रयोगः। कर्मणि युज् धातु, युज् धातुः युज्यते, प्र उपसर्गः प्रयुज्यते। कः अर्थः? प्रयोगं भवति। एतत् स्पष्टम्? अयं धातुः प्रयुज्यते। कथं प्रयुज्यते? अधिपूर्वकः, अधि उपसर्गपूर्वकः, नित्यम् इत्युक्ते सर्वदा। केवलम् इते इति नास्ति कदापि। इते, इयत्, इयाते, इयते इति नास्ति। सर्वदा अत्र अधि इति उपसर्गः स्थापनीय एव। अधि उपसर्गः अस्ति चेत् किं भवति? अधीयते। तत्र इकार इकारमेलनेन, क्षम्यताम्, अत्र ते इति अस्ति। अत्र कस्य गणस्य? द्वितीयगणस्य। अस्तु, ते इति आत्मनेपदी लट्लकार एकवचन प्रत्ययः खलु। यथा लभ लभते, वन्द वन्दते इति वयं जानीमः। अत्र धातुः इ, उपसर्गः अधि। दीर्घ तर्हि एतत् किमिति जानन्ति खलु भवन्तः? यथा वन्द अस्ति तर्हि किं भवति? वन्दते वन्दते इति भवति खलु। वन्द, तस्य परिवर्तनं भूत्वा वन्दते, न परिवर्तनं, किन्तु अस्य धातोः लट् लकार एकवचन प्रथमपुरुषरूपं वन्दति। अत्र ते इति प्रत्ययः। वयं जानीमः प्रत्ययः इत्युक्ते किं? आम् सफिक्स्। सफिक्स् इति। धातुः किम् अत्र? इ इति। उपसर्गः अधि So I'm just writing this terminology also. Like pratyah te iti, dhatuhu I iti, upasarga E. adhi. तर्हि आहत्य किं भवति? अधीते इति रूपं भवति। आहत्य इत्युक्ते मिलित्वा, अन्ततो गत्वा, अधीते। स्पष्टं? तर्हि साक्षात् धातु इ एव। तर्हि अस्य विषये किम् उक्तवान् अहम् अत्र? किमासीत् अत्र? अत्र पेज् 137 अधोभागे कोष्ठके किम् अस्ति? अधि इ, अधीते इति रूपं। कर्तरि, कर्मणि किं भवति? अधीयते। यकारः आगच्छति खलु कर्मणि। कर्मणि अत्र मध्ये यकारः आगच्छति।
अधीयते। कर्मणि मध्ये यकारः आगच्छति इति वयं जानीमः खलु सर्वत्र। Mhm. पठति, पठ्यते, चिनोति, चीयते, यकारः तु अस्ति एव मध्ये। तावदेव, तर्हि अधीयते। Ah. वन्द्यते। सत्यं। वन्द्यते, वन्द्यते, तत्र नकार दकार यकार अकारः वर्णचतुष्टयं तत्र। कर्मणि किं भवति? वन्द्यते। अत्र दकार नकार yakara akara. There are 4 letters in here. You can see that, right? And, क्षम्यताम्, वन्द्यते कर्मणि। स्पष्टं वा? Mhm. हा, गिरीश महोदय, प्रश्नः अस्ति भवतां मुखे। So in the table in Ashtadhyayi, which lakar should we find this? Is it lat lakar? कर्मणि प्रयोगः? कर्मणि प्रयोगः अत्र नास्ति एव। नास्ति। अत्र तिङन्तरूपाणि यत्र दत्तमस्ति तत्र केवलं लट् लिट् लुट् एतेषां कर्तरिप्रयोगानाम् एव रूपाणि। कर्मणि प्रयोगः अत्र आगच्छति अनन्तरं। So this is TBD. More examples are being added. Stay tuned. अत्र अस्ति खलु एकम् उदाहरणमस्ति, अध्येष्यते। अध्येष्यते इति कर्मणि प्रयोगः। अत्र लट् लकार कर्मणि प्रयोगः, तस्य चिन्ता मास्तु, किन्तु प्रयोगाणां विषये अत्र भविष्यत्काले अत्र उदाहरणानि इति सर्वं आगमिष्यन्ति। इदानीं नास्ति। तिङन्तरूपाणि यत्र दत्तमस्ति सर्वाणि रूपाणि कर्तरि प्रयोगे। अस्तु, उत्तमः प्रश्नः। आम्, तथैव अन्यानि रूपाणि सन्ति, कृदन्तरूपाणि, क्त प्रत्यय, क्तवतु, तुमुन् इत्येतेषां वित्रे अत्र भवेत् भविष्यत्काले। यथा ची धातोः चितः, चितः मीन्स् चोजन्, गम् धातोः गतः, तानि सर्वाणि अत्र। गन्तुं, तुमुनान्, तुमुन् प्रत्यान्त, तवतु गतवान्, तेषां विषये अत्र इति योजना अस्ति। यथा अत्र दत्तं वा? नास्ति कुत्रापि। योजना और आज्ञा। योजना इस् अरेञ्ज्मेण्ट्, व्यवस्था। अस्तु, तिङन्तरूपाणि तर्हि कर्मणि प्रयोगस्य विषये अत्र भवेत् अनन्तरं। तर्हि अत्र क्षम्यतां, प्रयोगाः इत्यनेन प्रायः अत्र अस्य धातोः प्रयोगः कुत्र दृश्यते इति एतेषां चिन्ता अस्ति। अत्र कर्मणि प्रयोगस्य विषये एव इति नास्ति, क्षम्यतां। तिङन्तरूपाणि अत्र कर्तरिप्रयोगाणां विषये, कृदन्तरूपाणि अत्र क्तवतु, क्त, तुमुन् तेषां विषये। प्रयोगाः इत्युक्ते यूसेज्, वेर् इस् दिस् धातु यूस्ड् इन् मोस्ट् कामन् पापुलर् बुक्स् लैक् भगवद्गीता, शिशुपालवधम् इति किञ्चित् अस्ति। वेर् इस् इट् यूस् दिस् धातु? Common examples. I don't think they meant to use karmani prayoga here. You might see a combination of kartari and karmani here, but the general plan over here, it seems, is tigantarupani will have dashalakare kani rupani, kradantarupani iti bhinnamasti, tavatu tumani iti vayam janimah. Prayoga has more usage where it is used, like this gam dhatu in Bhagavad Gita yam kutra asti, gantasi agachati, gachati asti, अप्राप्य योग संसिद्धिं काम गतिं कृष्ण गच्छति इति. So now you know how to use this Ashtadhyayi normally, right? We have been looking at various sections all along. Yeah. So this is still being under construction, right? Oh So yeah, slowly it is becoming richer and richer. It is just beautiful. There's so this much is effort. huge body of work. And this is about dhatu. Then we have sutrani, and then sutranam vyakhyanani. We have commentaries, sub-commentaries, commentaries on sub-commentaries, and there are different types of commentaries. Some are called as vrattis, some are called bhashya. It's amazing, but this is all coming together. The person behind this is a Google employee in Bay Area, by the way. Oh. Yeah. Nilesh Bodase namna kashchana janah. And are you Beautiful.
Are you contributing, Mahoday? I'm assuming. I contribute by this button. If I find some Okay, typo, okay. I just go here, I type this in, so he already gets the reference for which dhatu, from whom. This is optional. I send him, within 2 days he responds, fixed. So the search has to be good because it is from Google, no? Search will be nice. He also has a good one. So he also has an app, by the way. You can find ashtadhyayi.com app also. I have it on my iPhone. Oh, If you're nice. Android, it may be there, but same interface, same color scheme. He's doing a lot of work. God bless him. Yeah, amazing. So you also, if you find something, typo for sure, of course, make sure that, or if you have a question, you can ask that. Okay. तर्हि कर्मणि प्रयोगस्य विषये प्रश्नः? I think we covered परस्मै आत्मने अधिधातूनां कर्मणि प्रयोगे कथं. तर्हि if you wanted to look at, I think page 133 is good. Let's quickly look at it. It's a good recap. Do you have it all in front of you? Yeah. Mm-hmm. Okay, just maybe I'll just try sharing it if that helps and if that works. दृश्यते वा? It's a little twisted. Yeah. Okay. This is a good recap. तर्हि पठतु एकवारं. गिरा महोदय पठतु. अवधेयम् अवधेयम्. आम्. कर्तरि प्रयोगसम्बन्धवाक्यानां परिशीलनानन्तरं वयं कर्तरिप्रयोगस्य नियमान् एवं सङ्गृहीतुं शक्नुमः. कः अर्थः? कर्तरिप्रयोगे वाक्यानां क्रियापदं किमत्र? संग्रहीतुं. शक्नुमः. उत्तमं. शक्नुमः. तर्हि शक्नुमः इति कीदृशं पुरुषः कः? उत्तमपुरुषः. उत्तमपुरुषः. वचनं? बहुवचन. तर्हि उत्तमपुरुष बहुवचने सर्वदा कर्ता वयं. यथा अहम् आवां वयं. तर्हि वयं. तर्हि साक्षात् वाक्ये दृश्यते एव. वयं शक्नुमः. वयं किं शक्नुमः? सङ्ग्रहीतुं शक्नुमः. हि इति दीर्घ. वयं सङ्ग्रहीतुं शक्नुमः. कान् सङ्ग्रहीतुं शक्नुमः? नियमान्. एवं. कथम् एवं? तर्हि कान् नियमान्? कदा वयं कस्य, अहं पृच्छामि पुनरेकवारं, वयं कस्य नियमान् एवं सङ्गृहीतुं शक्नुमः? कर्तरिप्रयोगस्य. बहु उत्तमं. तर्हि अनन्तरं प्रश्नः उदेति, कदा वयं कर्तरिप्रयोगस्य नियमान् एवं सङ्गृहीतुं शक्नुमः? परिशीलनानन्तरं. परिशीलनानन्तरं. कस्य परिशीलनानन्तरं? Parishilanaantharam means Examination. Review. Examination, review, analysis. परिशीलनं. यथा गृहपाठं भवन्तः प्रेषयन्ति, अहं परिशीलनं करोमि इति वदामि तथा. परिशीलनम् इत्युक्ते examination, analysis. कस्य परिशीलनानन्तरं? तर्हि अर्थः स्पष्टः अस्य वाक्यस्य? तर्हि प्रथमं वाक्यं पठतु गिरा महोदय. कर्तरिप्रयोगे कर्तृपदं प्रथमाविभक्त्यन्तं भवति. कः अर्थः? When it is कर्तरिप्रयोग, then कर्तृपदं will be the prathama vibhakti. उत्तमम्. उदाहरणं? उदाहरणं is given. छात्रः श्लोकं पठति इति the छात्र इति कर्तृपदं. So it is the prathama vibhakti. प्रथमा विभक्त्यन्तम् अस्ति. तर्हि also get used to the terminology. प्रथमा विभक्त्यन्तम् इत्युक्ते किं? यस्य अन्ते
तादृशः प्रथमाविभक्तिप्रत्ययः अस्ति। विभक्तिप्रत्ययः अस्ति। हा, विभक्तिप्रत्ययः इत्युक्ते रामः, अन्ते विसर्गः सकारस्य स्थाने, विसर्ग रामौ, रामाः, प्रातिपदिकं राम खलु। तर्हि रामः, रामौ, रामाः, अत्र अन्ते प्रत्ययाः सुबन्तप्रत्ययाः विभक्त्यनुगुणं प्रत्ययाः प्रयुज्यन्ते तत्र। तर्हि पदं प्रथमाविभक्त्यन्तं, यथा अहं प्रश्नं पृच्छामि, श्लोकम् इति कीदृशं पदम्? तर्हि भवन्तः किं वक्तुं शक्नुवन्ति? श्लोकम् इति द्वितीयाविभक्त्यन्तं पदम्। What is the type of this term? कीदृशं पदं means what kind of term this is? श्लोकम्। तर्हि श्लोकम् इति द्वितीयाविभक्त्यन्तम् त्यन्तम् एकवचनम् एकवचनान्तम् इति वक्तुं शक्नुमः। द्वितीयाविभक्त्यन्तम् एकवचनान्तं नपुंसकलिङ्ग क्षम्यतां पुल्लिङ्गपदम्। स्पष्टम्? एतत् सर्वं वक्तुं शक्नुवन्ति। तर्हि उदाहरणम् अग्रे गोकुल महोदय पठितुं शक्यते वा? कर्तरिप्रयोगे कर्मपदं यदि भवति तर्हि द्वितीयाविभक्त्यन्तं भवति। द्वितीया तत्र ति दीर्घ। द्वितीयाविभक्त्यन्तं भवति। उदाहरणं यथा लेखकः ग्रन्थं लिखति इत्यत्र ग्रन्थम् इति द्वितीयाविभक्त्यन्तम् अस्ति। द्वितीयाविभक्त्यन्तम् अस्ति। द्वितीयाविभक्त्यन्तम् अस्ति। तर्हि कः अर्थः? ग्रन्थं लेखकः ग्रन्थम् इत्यत्र ग्रन्थम् इति ग्रन्थं द्वितीयाविभक्त्यन्तं पदम् अत्र वाक्ये। तर्हि प्रथमे वाक्ये द्वितीये वाक्ये च कः भेदः? अनयोः वाक्योः कः भेदः, कः आशयः? What are the main points that are mentioned in these two sentences, the one that Gira Mahodaya read and the one you read? Summary of these two. भवान् एव वदतु कर्तृपदम् संस्कृतभाषायां। is छात्र प्रथमवाक्ये छात्र इति कर्तृपदं प्रथमविभक्त्यन्तं। द्वितीयवाक्ये ग्रन्थम् इति कर्मपदं तस्य किं भवति? द्वितीयविभक्त्यन्तं। तर्हि भवान् एव एकवारं वदतु, केवलं नियमान् एव वदतु संस्कृतभाषायां। तत्र मा दृष्ट्वा। Okay, we can collectively try. Okay. यदि कर्तरि प्रयोग भवति तर्हि वाक्ये कर्तृपदम् इति प्रथमाविभक्त्यन्तं भवति। उत्तमं। कर्मपद इति द्वितीयाविभक्त्यन्तं भवति च। बहु उत्तमं, बहु उत्तमं। तावदेव आशयः। बहु उत्तमं। दीर्घं सम्भाषणं व्याख्यानं कृतवान् भवान्। बहु उत्तमं, तावदेव। तर्हि अत्र द्वितीयवाक्ये किञ्चित् अस्ति खलु, यदि भवति तर्हि अस्य कः आशयः? इदानीं गौरव महोदय प्रयत्नं करोतु। What is this? What are these words in parenthesis? If you did not have this, what would you miss? प्रश्नः स्पष्टः वा? आम्। गौरङ्गी कुत्र गच्छति भवान्? I think thinking mode. Yes. तर्हि अत्र एकवारं वदामि, भवान् पुनरेकवारं भवतः स्वस्य भाषया स्वस्य शब्दैः वदतु। अत्र किमुक्तं? कर्तरि प्रयोगे कर्तृपदं प्रथमाविभक्त्यन्तं भवति।
अत्र स्पष्टः छात्रः श्लोकं पठति क्रियापदम् अस्ति चेत् कर्ता अस्ति एव साक्षात् दत्तमस्ति नो चेत् अध्यरतमस्ति either explicitly said or implicitly assumed कर्तृपदम् अस्ति एव कर्तरी प्रयोगे कर्मपदं सर्वदा अस्ति वा तथा नियमः नास्ति यदि धातुः अकर्मकः अस्ति चेत् कर्मपदं नास्ति एव स्पष्टं तस्मात् कारणात् अत्र उक्तम् अस्ति यदि प्रयोगे कर्मपदं भवति तर्हि तत् कर्मपदं द्वितीया विभक्त्यन्तं भवति तर्हि कः आशयः यदि कर्तरी प्रयोगे कर्मपदं भवति तर्हि तत् कर्मपदं द्वितीया विभक्त्यन्तं भवति तावदेव कर्मपदं नास्ति चेत् अन्यः विषयः Next तर्हि chapter. Because it could be lekha likhati, right? Yeah. सत्यं लेखकः लिखति इति भवितुम् अर्हति सत्यं स्पष्टं वा गौरव महोदय तर्हि अग्रे पठेम आम् स्पष्टं। हा हा भवानेव पठतु अग्रिमः परिच्छेदः गौरव महोदय कर्तरि प्रयोगे इत्यत्र आरभ्य कर्तरि प्रयोगे कर्तुः क्रियापदस्य च वचनसम्बन्धः पुरुषसम्बन्धः च भवति। पठतु अग्रे कर्तृपदम् एकवचनान्तं चेत् क्रियापदम् अपि एकवचनान्तं भवति। कर्तृपदं द्विवचनान्तं बहुवचनान्तं वा चेत् क्रियापदम् अपि द्विवचनान्तं बहुवचनान्तं वा भवति। कर्तारम् अनुसृत्य प्रथमपुरुषस्य मध्यमपुरुषस्य उत्तमपुरुषस्य वा क्रियापदस्य प्रयोगः भवति। उत्तमं तर्हि कः आशयः एते सर्वे नियमाः कर्तरि प्रयोगस्य विषये एव इति भवन्तः जानन्ति खलु आम्। एते त्रयः नियमाः कर्तरि प्रयोगे प्रत्येकस्मिन् वाक्ये प्रथमं पदं किम् अस्ति कर्तरि प्रयोगे प्रथमं वाक्यं कर्तुः विषये वदति कर्तुः किं प्रथमा विभक्तिः द्वितीयं वाक्यं कर्मणः किं क्षम्यतां प्रथमं वाक्यं कर्तुः प्रथमा विभक्तिः इति वदति द्वितीयं वाक्यं कर्तरि प्रयोगे कर्मणः द्वितीया विभक्तिः इति वदति अनन्तरं किमस्ति कस्मिंश्चित् अपि वाक्ये कर्तृपदं कर्मपदं तृतीयं किं वाक्यमस्ति चेत् अंशत्रयम् अपेक्षिताः खलु अपेक्षितं क्रियापदम् क्रियापदं तावदेव क्रियापदं, if there is a sentence there is a कर्तृपदं कर्मपदं क्रियापदं क्रियापदं। तर्हि कर्तरि प्रयोगे कर्तृपदस्य किं प्रथमा विभक्तिः कर्तरि प्रयोगे कर्मपदस्य किं द्वितीया विभक्तिः तृतीयवाक्ये कर्तरि प्रयोगे क्रियापदस्य किम् इति उक्तमस्ति किं भवति क्रियापदस्य कर्तुः क्षम्यतां क्रियापदस्य वचनसम्बन्धः पुरुषसम्बन्धः च भवति कथं भवति कर्तुः क्रियापदस्य च द्वयोः सम्बन्धः भवति एतत् स्पष्टं स्पष्टं कथं सम्बन्धः भवति वचनसम्बन्धः पुरुषसम्बन्धः वचनसम्बन्धः इत्युक्ते किम् अत्र उक्तमस्ति कर्तृपदम् एकवचनान्तं चेत् क्रियापदमपि एकवचनान्तं भवति उदाहरणार्थं छात्रः श्लोकं पठति छात्रः एकवचनान्तं क्रियापदं पठति अपि एकवचनान्तं यदि अत्र अहं छात्रौ इति द्विवचनान्तं प्रयोगं करोमि चेत् छात्रौ श्लोकं पठतः उत्तमं पठतः पठति पठतः पठतं पठन्ति क्षम्यताम् अनन्तरं कर्तृपदं द्विवचनान्तं बहुवचनान्तं वा चेत् क्रियापदमपि द्विवचनान्तं बहुवचनान्तं वा भवति इति स्पष्टं पुरुषस्य विषये अन्तिमं वाक्यं कर्तारम् अनुसृत्य कर्तारम् इत्युक्ते कर्ता कर्तारौ कर्तारः कर्तारं कर्तारौ कर्तारः कर्तापदस्य कर्तृप्रातिपदिकस्य द्वितीया विभक्ति एकवचनं
मातारं पितरं कर्तारं कर्तारम् अनुसृत्य कीदृशं पदं लबन्त उपसर्गः अस्ति तस्मात् कारणात् य दृश्यते नो चेत् त्वा अस्ति खलु गत्वा भवति आगत्य तथा अनुसृत्य सृधातुः सरति सर्पः वयं जानीमः सर्पः किं करोति सरति सरणं संसारः सर्वे शब्दाः अस्मात् धातोः एव आगताः अनुसृत्य इत्युक्ते फॉलो अनुसरति कम् अनुसरति अत्र कर्तारम् अनुसृत्य प्रथमपुरुषस्य मध्यमपुरुषस्य उत्तमपुरुषस्य वा क्रियापदस्य प्रयोगः भवति क्रियापदस्य प्रयोगः कर्तुः वचनानुगुणं वचनम् अनुसृत्य एकं द्वितीयं किं कर्तुः पुरुषम् अनुसृत्य क्रियापदस्य अपि तादृशः पुरुषप्रयोगः भवति यदि अत्र अहं छात्र इत्यस्य स्थाने त्वम् इति वदामि त्वं श्लोकं किं भवति पठाव त्वं मध्यमपुरुषः पठसि उत्तमं पठ सॉरी न लट्लकारे पठसि Patashi. पठति पठतः पठन्ति पठसि पठतः पठथः पठथ पठानि क्षम्यतां पठामि पठावः पठामः सत्यं पठ धातोः रूपाणि किं भवति पठति पठतः पठन्ति पठसि त्वं पठसि युवां पठतः यूयं पठतः यूयं पठथ पठथ अहं पठामि Patami. आवां पठावः वयं पठामः तर्हि अत्र वचनानुगुणम् एतानि रूपाणि पठति पठतः पठन्ति एकवचनं द्विवचनं बहुवचनं पुरुषानुगुणम् उत्तमपुरुषे प्रथमपुरुष सॉरी मध्यमपुरुष प्रथमपुरुषे पठति मध्यमपुरुषे पठसि उत्तमपुरुषे पठामि तर्हि प्रथम मध्यम उत्तमपुरुषम् इति अहम् उक्तवान् तर्हि कस्य पुरुषम् अनुसृत्य एतानि रूपाणि कर्तुः सः पठति त्वं पठसि अहं पठामि तर्हि कर्तुः कर्तारम् अनुसृत्य क्रियापदस्य प्रयोगः भवति पुनरेकवारं वदामि कर्तारम् अनुसृत्य क्रियापदस्य प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः वा प्रयोगः भवति तदेव वाक्यमत्र दत्तं कर्तारम् अनुसृत्य क्रियापदस्य प्रथमपुरुषस्य मध्यमपुरुषस्य उत्तमपुरुषस्य वा प्रयोगः भवति इति वयं जानीमः तर्हि अत्र नियमरूपेण दत्तमस्ति गुड रिकैप थ्रू प्रॉपर टर्मिनोलॉजी स्पष्टम् तर्हि अग्रे पुनरेकवारं गिरा महोदय पठतु एतान् उदाहरणानि आम् उदाहरणं यथा छात्रः श्लोकं पठति इति वचनसम्बन्ध छात्र एकवचन कर्तृपदं पठति इति एकवचन क्रियापदम् उत्तमं द्वितीय उदाहरणे छात्रौ श्लोकं पठतः इति छात्रौ इस् द्विवचनान्तं कर्तृपदं छात्रौ इति द्विवचनान्तं कर्तृपदं पठतः इति क्रियापदं द्विवचनान्तं क्रियापदम् अग्रे छात्राः श्लोकं पठन्ति इति छात्राः कर्तृपदं बहुवचनान्तं कर्तृपदम्
हाँ, बहुवचनान्त्यन्तम् वचन अंतम बहुवचनान्तम बहुवचन अत्र पठतु बहुवचनान् बहुवचनान्तम् उत्तमं छात्राः इति पठन्ति हाँ, क्रियापदनान्तं न न न बहुवचनान्तं क्रियापदं छात्रः बहुवचनान्तं कर्तृपदं छात्रो कर्तृपदं छात्राः कर्तृपदं पठति पठतः पठन्ति कर्म क्रियापदं कीदृशं क्रियापदम् कर्तृपदम् एकवचनान्तं कर्तृपदं द्विवचनान्तं कर्तृपदं बहुवचनान्तं कर्तृपदम् अत्र किं क्रियापदं क्रियापदं क्रियापदम् एकवचनान्तं क्रियापदं द्विवचनान्तं क्रियापदं बहुवचनान्तं क्रियापदं तावदेव क्रियापदम् अत्र किं भवति भवती एव पठतु पुरुषसम्बन्धः हा पठतु वाक्यानि एतानि the other side आम् ख सः कार्यं करोति so सः representing पुरुष संस्कृतभाषायां वदतु आरम्भे सर्वाणि वाक्यानि पठन्तु सः कार्यं करोति द्वितीयं वाक्यं कार्यं करोति सः न न त्वं आरम्भे कार्यं करोषि हा अहं कार्यं करोमि उत्तमम् so इदानीं सः त्वम् अहं पुरुष भेदः हा कर्तृपदं कर्तृपदं पुरुषभेदः सः प्रथमपुरुष त्वं मध्यमपुरुष प्रथमपुरुषान्तं कर्तृपदम् प्रथमपुरुष कर्तृपदं प्रथमपुरुषान्तं नास्ति क्षम्यतां शान्तं न न न अत्र शान्तं न गच्छति अत्र पुरुषानुगुणं कर्तृपदस्य अन्तं पुरुषानुगुणं कर्तृपदस्य प्रत्यभिन्नं नास्ति केवलं कथं वदामः अत्र कर्तृपदस्य प्रथमपुरुषः रूपम् प्रथमपुरुष कर्तृपदं तथैव करोति इति प्रथमपुरुषे तथा वदतु चिन्ता मास्ति अत्र प्रथमपुरुषः कर्तृपदस्य क्रियापदस्य अपि प्रथमपुरुषः त्वम् इति मध्यमपुरुषस्य प्रयोगः क्रियापद करोषि उत्तमम् अहं उत्तमपुरुषस्य क्रियापद करोमि उत्तमपुरुष उत्तमं तर्हि एते अंशाः अस्माभिः किं लिखितमस्ति एते अंशाः अस्माभिः पूर्वमपि परिशीलिताः स्युः एव कः अर्थः स्युः इत्युक्ते किम् उत्तमपुरुष बहुवचन कः लकारः प्रथमपुरुषे एव भवति बहुवचनं sorry प्रथमपुरुष बहुवचन is it लोट् लकार न विधिलिङ्गलकार विधिलिङ्गलकार अस् धातुः एव स्युः मीन्स् आम् सम्भावना विधिः स्युः पठिताः स्युः परिशीलिताः स्युः तप्रत्ययान्तरूपं परिशीलिताः स्युः के एते अंशाः तर्हि तप्रत्यये कर्मणि प्रयोगः भवति अस्माभिः दृष्टमस्ति यथा पठितः ग्रन्थः पठितः केन बालकेन परिशीलितः केन अस्माभिः
वयम् इत्यस्य अस्मत्पदस्य बहुवचन तृतीया विभक्ति रूपम्। तृतीया विभक्ति बहुवचन। हाँ, अस्य कर्तरिप्रयोगे परिवर्तनं करोतु। Forgets you for a moment. वयं This is already karmani prayoga, by the way. What this sentence in English is saying is these amshaha ityukte topics. These topics should have been examined earlier by us. These topics should have been examined earlier by us. Supply only. Eva means certainly. Clear? So this is already karmani prayoga. So it is karmani because of asmabhihi tritiya or Parishilitaha. Ishilitaha. So if we have to do the karmani, can we say ete anshaha vayam purvamapi परिशीलनं कुर्मः कृतवन्तः कृतवन्तः। भूतकालपि अस्ति खलु अत्र। उत्तमं। तर्हि वयं पूर्वमपि एतान् अंशान्, now this will become द्वितीया विभक्ति, परिशीलितवन्तः तथा भवितुमर्हति। वयं पूर्वमपि एतान् अंशान् परिशीलितवन्तः। स्युः, स्युः is a different thing, we can supply it there also. अस्तु। तर्हि कर्मणि प्रयोगस्य विषये अत्र दत्तमस्ति। गोकुल महोदय पठतु अग्रे। एवमेव कर्मणि प्रयोगसम्बन्ध वाक्यानि परिशील्य वयं कर्मणि प्रयोगस्य नियमान् एवं संग्रहीतुं शक्नुमः। उत्तमं। तर्हि अत्र किं सङ्गृहीतुं शक्नुमः वयं किं संग्रहीतुं शक्नुमः वयं नियमान्। कर्मणि प्रयोगस्य नियमान्। कदा परिशील्य, आफ्टर् परिशीलनं कृत्वा, परिशीलनानन्तरं परिशील्य समानार्थकः। केषां परिशीलनानन्तरं कर्मणि प्रयोगसम्बन्ध वाक्यानि परिशील्य। स्पष्टम्। अत्र किं दत्तमस्ति? कर्तरि प्रयोगसम्बन्धवाक्यानां परिशीलनानन्तरम् अत्र कर्मणि प्रयोगसम्बन्धवाक्यानि परिशील्य। किञ्चित् भेदः अस्ति। परिशीलनानन्तरम् अत्र षष्ठी विभक्ति अस्ति, तस्मात् पूर्वं कस्य परिशीलनानन्तरम् इति प्रश्नः उदेति खलु। तस्मात् कस्य इत्यस्य उत्तरस्य स्थाने उत्तरं यद् भवति तत्र षष्ठी विभक्ति प्रयोगः। अत्र प्रश्नः किं वदति? परिशील्य। किं परिशील्य? कर्मणि प्रयोगसम्बन्धवाक्यानि द्वितीया विभक्तिरूपम्। अयं भेदः स्पष्टः। Depending on usage, if you say after having studied, Kartari prayog. So in the beginning it says Kartari prayoga sambandha vakyanam. वाक्यानां षष्ठी। किमर्थं? परिशीलनानन्तरं। अत्र प्रश्नः किं भवति? कस्य परिशीलनानन्तरम्? अत्र किं परिशील्य? तर्हि सेम् कान्सेप्ट्। नौ नियमः दत्तः। पठतु गोकुल महोदय। कर्मणि प्रयोगे कर्तृपदं तृतीया विभक्त्यन्तं भवति। कः अर्थः? कर्मणि प्रयोग एकनिमिषम्। अत्रापि सा एव व्यवस्था। प्रथमं वाक्यं कर्तृपदस्य विषये, द्वितीयं वाक्यं कर्मपदस्य विषये, तृतीयं वाक्यं क्रियापदस्य विषये। यथा वयं दृष्टवन्तः अत्र कर्तरिप्रयोगे कर्तृपदस्य किं, कर्तरिप्रयोगे कर्मपदस्य किं, कर्तरिप्रयोगे क्रियापदस्य किं, तथैव अत्रापि कर्मणि प्रयोगे कर्तृपदस्य, कर्मपदस्य, क्रियापदस्य। प्रथमं वाक्यं किं वदति? कर्मणि प्रयोगे वाक्य अस्ति चेत् कर्तृपदं तृतीया विभक्त्यन्तम् अस्ति। उत्तमं, बहु उत्तमं। द्वितीयं वाक्यं? कर्मणि प्रयोगे कर्मपदं प्रथमा विभक्त्यन्तं भवति। कर्मणि प्रयोगवाक्यस्य
कर्मपदं प्रथमविभक्त्यन्तम् अस्ति। उत्तमम्। अग्रे कर्मणि प्रयोगे कर्मः क्रियापदस्य च वचनसम्बन्धः पुरुषसम्बन्धः च भवति। तर्हि कः भेदः अत्र अत्र कर्तरिप्रयोगे क्रियापदस्य वचनसम्बन्धः पुरुषसम्बन्धः च भवति। केन सह? कर्त्रा सह। कर्त्रा सह, अत्र कर्मणा सह। कर्मसः, कर्मणा सह अत्र कर्म। किञ्चित् भिन्नं अस्ति अन्वयः। कर्मणः क्रियापदस्य च सम्बन्धः, अत्र कर्तुः क्रियापदस्य च सम्बन्धः। तर्हि अत्र उदाहरणम् अस्ति। अत्र अग्रे पठतु भवानेव। कर्मपदं कर्मपदम् एकवचनान्तं चेत् क्रियापदमपि एकवचनान्तं भवति। कर्मपदं द्वितीयान्तं बहुवचनान्तं वा चेत् क्रियापदमपि द्वितीयान्तं बहुवचनान्तं वा भवति। द्विवचनान्तं, द्वितीयान्तमिति न, द्विवचनान्तं। द्विवचनान्तं बहुवचनान्तं वा भवति। कर्म अनुसृत्य प्रथमपुरुषस्य, मध्यमपुरुषस्य, उत्तमपुरुषस्य वा क्रियापदस्य प्रयोगः भवति। अत्र एरो अस्ति खलु। क्रियापदस्य सम्बन्धः कर्त्रा सह, अत्र कर्तरिप्रयोगे। वचनानुगुणं पुरुषानुगुणं। वचनानुगुणं कथं क्रियापदस्य परिवर्तनं भवति? एतानि उदाहरणानि। पुरुषानुगुणं क्रियापदस्य रूपाणि कथं परिवर्तन्ते? एतानि उदाहरणानि। कर्मणि प्रयोगे क्रियापदस्य कर्मणः सम्बन्धः भवति। तर्हि शिरीष महोदय उदाहरणानि दृष्ट्वा निरूपणं करोतु। उदाहरणानि पठित्वा निरूपणं करोतु कृपया। बालकेन चाकलेहः खाद्यते। चाकलेहः, बालकेन चाकलेहौ खाद्येते। बालकेन चाकलेहाः खाद्यन्ते। सो प्रथमवाक्ये कर्मणः एकमेव चाकलेहः अस्ति, तत् कारणं क्रियापदं खाद्यते इति भवति। द्वितीया वाक्ये द्वे चाकलेहः द्वौ चाकलेहौ भवतौ भवतः, भवति, भवतः, भवन्ति। उत्तमं। तत् कारणं क्रियापदं खाद्येते इति भवति। तृतीयवाक्ये बहूनि बहवः चाकलेहाः इति सन्ति भवन्ति। तत् कारणं क्रियापदं खाद्यन्ते इति स्थापयति। बहु उत्तमं, बहु उत्तमं। तर्हि आहत्य किं? कर्मणः क्रियापदस्य च सम्बन्धः, अत्र कर्तुः क्रियापदस्य च सम्बन्धः, अयं मुख्यविषयः खलु। तर्हि एकनिमिषम्, एतत् स्पष्टं चेत् गौरवमहोदय पठितुं शक्यते? शिरीष महोदयेन यत् पठितं तत् किं स्थापयति? वचनसम्बन्धः। चाकलेहः, चाकलेहौ, चाकलेहाः, खाद्यते, खाद्येते, खाद्यन्ते। अत्र किं स्पष्टं भवति? कर्मणः वचनानुगुणं क्रियापदस्य वचनं। तर्हि अत्र किं? पुरुषानुगुणं किम् इति। सम्बन्धः द्विधा भवति खलु अत्र, वचनसम्बन्धः, पुरुषसम्बन्धः। स्पष्टं वा? तर्हि पुरुषसम्बन्धस्य प्रश्नः नास्ति। गौरव महोदय पठतु अग्रे। अस्ति वा महोदय? म्यूट् मध्ये भवान्, यदि भवान् वदति किञ्चित् तर्हि अस्माभिः न श्रूयते। प्रायः व्यस्तः कुत्रचित्। गिरा महोदय पठतु कृपया।
तो बालकेन सह ताड्यते, बालकेन त्वं ताड्यसे, बालकेन अहं ताड्यते, ताड्ये। ताड्ये। ताड्ये, ऐ एम् सोरि, हा, हा। ताड्ये। तर्हि किं भवति अत्र? तो बालकेन तो इति समान, हम्म, परन्तु तस्य सः त्वम् अहं पुरुषभेदः सन्ति, हा, तत् कारणं सः क्रियापदं भेद भेदः भवति। तर्हि भवति। कर्मणि प्रयोगे पुरुषानुगुणं क्रियापदस्य परिवर्तनम् इत्यस्य विषये बहुवारं प्रयोगः न भवति लौकिके तादृशं। यथा चाकलेहस्य विषये वयं पठितवन्तः, तादृशं ज्ञानम् आवश्यकम्। In कर्मणि प्रयोग, because the कर्मपदस्य वचनम् is भिन्नं, क्रियापदं will be भिन्नं. That is most commonly used. पुरुषभेदानुगुणं क्रियापदस्य परिवर्तनं, these examples are not commonly needed. But you follow the difference in this. ताड्यते means beaten by. बेटर् हा, अत्र किं भवति? बालकेन सह ताड्यते। कश्चन अन्यः जनः, रमेशः, सुरेशः, सः ताड्यते। केन? बालकेन. He is bitten by the boy. Ha, okay. We just ate a chocolate, right? So there has to be some action. So here, what is the It's difference? beautiful. Tvam tadyase. You are beaten Yeah, by the boy. boy. So tadyase is beaten by, specific to Madhyama Purusha. Okay. This indicated if somebody says Balakena tadyase, Tvam is assumed. You don't have to supply Tvam. That's Sanskritam. The meaning that you are beaten by is assumed. So Tvam ityasya avashyakata nasti atra. है ना? So this is Sanskritam. Balakena tadyase. It's clear. It's not Ramesha, Suresha. It's about you. It's You you. better be careful. Or taking it even a little more serious. If Balakena tadye, it is not about anybody. It's about me now. Right? So Me also. tadye, atra purushaha uktaha. Tadye. Aham, you don't have to write aham. You don't have to write tvam here. But here it's necessary because Prathama Purushe saha sa kimapi bhavitumarhati Ramesha Suresha. Spashtam. Etadrisham, you don't use this as much, but you'll see this in our poetry and other places. तर्हि आहत्य अत्र समयस्य प्रायः समापनं भवति. अहमेव वदामि अत्र वचनसम्बन्धः पुरुषः. I think this is a very simple, nice chart. कर्तृपदं, कर्मपदं, क्रियापदं. प्रत्येकस्मिन् वाक्ये अंशत्रयं भवति एव. कर्तृपदं, कर्मपदं, क्रियापदं. कर्तरिप्रयोगे किं भवति? कर्तुः क्रियापदस्य सम्बन्धः. Arrow jumps from here to here. बालकः पठति, बालकौ पठतः, बालकाः पठन्ति. बालकः पठति, त्वं पठसि, अहं पठामि. वचनसम्बन्धः, पुरुषसम्बन्धः. स्पष्टम्? कर्मणि प्रयोगे कर्मपदस्य क्रियापदस्य सम्बन्धः. The jump is here. बालकेन श्लोकः पठ्यते, बालकेन श्लोकौ पठ्येते, बालकेन श्लोकाः पठ्यन्ते. वचनसम्बन्धः. तथैव पुरुषसम्बन्धः अपि भवितुम् अर्हति. That will be a little difficult here to insert the पुरुषसम्बन्धः. Because balakena tvam pathyase, you will be read by the boy, which kind of not intuitive. That's what I'm trying to say. Purusha sambandha karmani, you don't see those many examples. Okay. Yeah, yeah. Vachana sambandha purusha sambandha kartari prayoga samanye asti. कर्मणि वचन संबंधः सर्वत्र दृश्यते. कर्मणि पुरुष संबंधेन कथं भेदः जायते इत्यस्य विषये उदाहरणानि तादृशानि न सन्ति. ओके. अस्तु, तर्हि एतत् पुनरावलोकनम्. I think you got good review of the कर्मणि प्रयोगः. तर्हि यदि गृहपाठं न कृतं चेत् तर्हि कृपया एतस्मिन् सप्ताहे कुर्वन्तु. अग्रिमे सप्ताहे अग्रे सरेम. स्थगयामः अत्र. तर्हि अन्तिमां प्रार्थनां करोतु कृपया. गिरा महोदय एव करोतु.
ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ नमः सर्वेभ्यः धन्यवादाः पुनर्मिलामः धन्यवादः महोदय पुनर्मिलामः हरिः धन्यवाद